वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गणनाथ सरस्वति रविशुक्रबृहस्पति पञ्चैतानि स्मरेन्नित्यं वेदवाणी प्रवर्तते। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां भिषजे भवरोहिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। श्रुतिस्मृतिनदीपूर्णं शास्त्रकल्लोलसङ्कुलम् विष्णुभक्तिमहाफेनं वन्देऽहं शौनकार्णवम्। शन्नो देवीरभिष्टयापो भवन्तु पीतये संयोरभिस्रवन्तु नः। अथ प्रथमं काण्डम्। ॐ ये त्रिसप्ताः पर्यन्ति विश्वारूपाणि बिभ्रतः वाचस्पतिर्बलादेषां तन्वो अद्य दधातु मे। पुनरेहि वाचस्पते देवेन मनसा सह वसोऽस्पते निरमयमय्येवास्तु मयि श्रुतम्। इहैवाभिवितनोभे आर्त्रीवज्जया वाचस्पतिर्निगच्छतु मय्येवास्तु मयि श्रुतम्। उपहूतो वाचस्पतिरुपास्मान् वाचस्पतिर्भयता स्वां श्रुतेन गमे महिमा श्रुतेन निराधिषि। विद्मा शरस्य पितरम् पर्जन्यम् भूरिधायसम् विद्मोऽश्वस्य मातरम् पृथिवीम् भूरिवर्पसम्। ज्याके परेणो नमाश्मानम् तन्वम् धृधि वेणुर्वरीयोरातीरपद्मेषाम् स्याकृधि। वृक्षं यद्गावः परिषस्वजानानुस्फुरम् शरमर्चम् त्रिभुम् शरोमस्मद्यामयदिद्युमिन्द्र। यदाद्याम् च पृथिवीम् चान्तस्तिष्ठति जनम् एवारोगम् चाश्रावम् चान्तस्तिष्ठतो मुञ्जयित्। विद्माशरस्य पितरम् पर्जन्यम् शतवृष्ण्यम् तेना ते तन्वे शङ्करम् पृथिव्याम् देहे निषेचनम् बहिष्टेः अस्तु बालिति। विद्माशरस्य पितरम् मित्रम् शतवृष्ण्यम् तेना ते तन्वे शङ्करम् पृथिव्याम् ते निषेचनम् बहिष्टेः अस्तु।